आर्द्रायै प्रियङ्गवञ्चरम् पयसि निरवपते ततो वै स पशुमानभवत् पशुमान हवै भवति ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति रुद्राय स्वाहार्द्रायै स्वाहा पिण्डमानायै स्वाहा पशुभ्यः स्वाहेति वृक्षा वा इयमलोमकासीत् सा कामयता ओषधीभिर्वनस्पतिभिः प्रजायेयेति सैतमदित्यै पुनर्वसुभ्याम् चरन्निरवपत् ततो वा इयमोषधीभिर्वनस्पतिभिः प्राजायत प्रजायते हवे प्रजया पशुभिः ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति आदित्यै स्वाहा पुनर्वसुभ्याम् स्वाहा भूत्यै स्वाहा प्रजात्यै स्वाहेति बृहस्पतिर्वा अकामयता ब्रह्मवर्चसे स्यामिति स एतम् बृहस्पतये दिश्यायनैवारम् चरम् पयसि निरवपत् ततो वै स ब्रह्मवर्चस्य भवत् ब्रह्मवर्चसी हवै भवति ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति बृहस्पतये स्वाहा दिश्याय स्वाहा ब्रह्मवर्चसाय स्वाहेति देवासुराः संयत्ता आसन् ते देवाः सर्पेभ्यः श्रेष्ठाभ्यः आज्येकरम्भन्निरवपन् तानेताभिरेव देवताभिरुपानयन् एताभिर्हवै देवताभिर्जुषन्तम् भ्रातृव्यमुपनयते ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति सर्पेभ्यः स्वाहा श्रेष्ठाभ्यः स्वाहा दन्तशूकेभ्यः स्वाहेति पितरो वा अकामयन्त पितृलोकरुद्धयामेति तयेदम् पितृभ्यो मघाभ्यः पुरोडाशकम् षट्कपालन्निरवपन् ततो वै ते पितृलोक आर्ध्रुवन् पितृलोके हवारुध्नोति ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति पितृभ्यः स्वाहा मघाभ्यः स्वाहा नघाभ्यः स्वाहा गदाभ्यः स्वाहा रुन्धतेभ्यः स्वाहेति अर्यमा वा अकामयत पशुमान् स्यामिति स एतमर्यम्णे फल्गुणेभ्याम् चरन्निरवपत् ततो वै स पशुमानभवत् पशुमान् हवै भवति ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति अर्यम्णे स्वाहा फल्गुणेभ्यः स्वाहा पशुभ्यः स्वाहेति भगो वा अकामयत भगे श्रेष्ठे देवानागस्यामिति स एतम् भगाय फल्गुनेभ्याम् चरन्निरवपत् ततो वै स भगे श्रेष्ठे देवानामभवत् भगे हवै श्रेष्ठे समानानाम् भवति ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति भगाय स्वाहा फल्गुनेभ्यः स्वाहा श्रेष्ठ्याय स्वाहेति सविता वा अकामयत शृण्मे देवादधीरन् सविता स्यामिति स एतकम् सवित्रे हस्ताय पुरोडाशम् द्वादशकपालन्निरवपदाशूनाम् व्रीहीणाम्
ततो वै तस्मै श्रद्धेवा अदधत सविता भवते श्रद्धवा अस्मै मनुष्या दधते सविता समानानाम् भवति ययेतेन हविषा यजते यवुचैन देवम् वेद स्तोत्र जुहोति सवित्रे स्वाहा हस्ताय स्वाहा ददते स्वाहा प्रणते स्वाहा प्रयच्छते स्वाहा प्रतिगृह्णते स्वाहेति त्वष्टा वा अकामयत चित्रम् प्रजाम् विन्देयेति स्वयेतम् त्वष्टे चित्राणि पुरोडाशमष्टाकपालन्यरपपते अतो वै स चित्रम् प्रजामविन्दत चित्रकम् हवै प्रजाम् विन्दते ययेतेन हविषा यजते यवुचैन देवम् वेद स्तोत्र जुहोति त्वष्ट्रे स्वाहा चित्रायै स्वाहा चैत्राय स्वाहा प्रजायै स्वाहेति आयुर्वा अकामयत कामचारमेषु लोकेष्वभिजयेयमिति स एतद्वायवे निष्ट्याये गृह्णे दुग्धम् वयो निरवपते ततो वै स कामचारमेषु लोकेष्वभ्यजयते कामचारकम् हवा येषु लोकेष्वभिजयति ययेतेन हविषा यजते यवुचैन देवम् वेद स्तोत्र जुहोति वायवे स्वाहा निष्ट्यायै स्वाहा कामचाराय स्वाहाभिजित्यै स्वाहेति इन्द्राग्नी वा कामयेताम् श्रेष्ठ्यम् देवानामभिजये वेति तारेदमिन्द्राग्निभ्याम् विशाखाभ्याम् पुरोडाशमेकादशकपालन्निरवपताम् ततो वै तौ श्रेष्ठ्यम् देवानामभ्यजयताम् श्रेष्ठ्यकम् हवे समानानामभिजयति ययेतेन हविषा यजते यवुचैन देवम् वेद स्तोत्र जुहोति इन्द्राग्निभ्यागस्वाहा विशाखाभ्यागस्वाहा श्रेष्ठ्याय स्वाहाभिजित्यै स्वाहेति अथैतत्पौर्णमास्या आज्यन्निर्वपदे कामो वै पौर्णमासी काम आज्यम् कामेनैव कामकम् समर्थयते क्षिप्रमेण कंस काम उपनमते येन कामेन यजते स्तोत्र जुहोति पौर्णमास्ये स्वाहा कामाय स्वाहा गत्यै स्वाहेति मित्रो वा अकामयत मित्रधेयमेषु लोकेष्वभिजयेयमिति स एतम् मित्रायानुराधेभ्यश्चरुन्निरपपते ततो वै स मित्रधेयमेषु लोकेष्वभ्यजयते मित्रधेयकम् हवा येषु लोकेष्वभिजयते ययेतेन हविषा यजते यवुचैन देवम् वेद स्तोत्र जुहोति मित्राय स्वाहानुराधेभ्यः स्वाहा मित्रधेयाय स्वाहाभिजित्यै स्वाहेति इन्द्रो वा अकामयत ज्येष्ठ्यम् देवानामभिजयेयमिति सलेदमिन्द्राय ज्येष्ठायै पुरोडाशमेकादशकपालन्निरवपन्महाव्रीहीणाम् ततो वै स ज्येष्ठ्यम् देवानामभ्यजयत ज्येष्ठकम् हवै समानानामभिजयति ययेतेन हविषा यजते यवुचैन देवम् वेद स्तोत्र जुहोति
इन्द्राय स्वाहा ज्येष्ठायै स्वाहा ज्येष्ठ्याय स्वाहाभिजित्यै स्वाहेति प्रजापतिर्वा अकामयत मूलम् प्रजाम् विन्देयेति स एतम् प्रजापतये मूलाय चरण्यरवपत् ततो वै स मूलम् प्रजामविन्दत मूलकम् हवे प्रजाम् विन्दते ययेतेन हविषा यजते यवुचैन देवम् वेद सोऽत्र जुहोति प्रजापतये स्वाहा मूलाय स्वाहा प्रजायै स्वाहेति आपो वा अकामयन्त समुद्रम् काममभिजये वेति तायेतमध्योषाढाभ्यश्चरण्यरमपन् ततो वेताः समुद्रम् काममभ्यजयन् समुद्रकम् हवे काममभिजयति ययेतेन हविषा यजते यवुचैन देवम् वेद सोऽत्र जुहोति अभ्यः स्वाहा षाढाभ्यः स्वाहा समुद्राय स्वाहा कामाय स्वाहा अभिजित्यै स्वाहेति विश्वे वै देवा अकामयन्त अनवजय्यम् च ये मेति तयेदम् विश्वेभ्यो देवेभ्यो षाढाभ्यश्चरण्यरवपन् ततो वै तेन पजय्यमजयन् अनपजय्यकम् हवै जयति ययेतेन हविषा यजते यवुचैन देवम् वेद सोऽत्र जुहोति विश्वेभ्यो देवेभ्यः स्वाहा षाढाभ्यः स्वाहा अनवजय्याय स्वाहाजित्यै स्वाहेति ब्रह्म वा अकामयत ब्रह्मलोकमभिजयेयमिति तदेदम् ब्रह्मणेऽभिजिते चरण्यरवपते ततो वेदद्ब्रह्मलोकमभ्यजयते ब्रह्मलोकम् हवा अभिजयते ययेतेन हविषा यजते यवुचैन देवम् वेद सोऽत्र जुहोति ब्रह्मणे स्वाहाभिजिते स्वाहा ब्रह्मलोकाय स्वाहाभिजित्यै स्वाहेति विष्णुर्वा अकामयत पुण्यङ्गश्लोककम् शृण्वेय नमा पापी कीर्तिरागच्छेदिति स एदम् विष्णवे श्रोणायै पुरोडाशन्त्रिकपालन्निरवपते ततो वै स पुण्यङ्गश्लोकमशृणुत नैनम् पापी कीर्तिरागच्छते पुण्यकम् हवै श्लोककम् शृणुते नैनम् पापी कीर्तिरागच्छति ययेतेन हविषा यजते यवुचैन देवम् वेद सोऽत्र जुहोति विष्णवे स्वाहा श्रोणायै स्वाहा श्लोकाय स्वाहा श्रुताय स्वाहेति वसवो वा अकामयन्त अग्रम् देवतानाम् परीयामेति तयेदम् वसुभ्यः स्रविष्ठाभ्यः पुरोडाशमष्टाकपालन्निरवपन् ततो वै तेऽग्रम् देवतानाम् पर्यायन् अग्रगम् हवै समानानाम् पर्येति ययेतेन हविषा यजते यवुचैन देवम् वेद सोऽत्र जुहोति वसुभ्यः स्वाहा श्रविष्ठाभ्यः स्वाहा अग्राय स्वाहा परेत्यै स्वाहेति इन्द्रो वा अकामयत दृढो शिथिलस्यामिति स एतम् वरुणाय शतभिषजे भेषजेभ्यः पुरोडाशन्दशकपालन्यरवपत्कृष्णाणाम् व्रीहीणाम् ततो वै स दृढो शिथिलो भवते दृढो हवा अशिथिलो भवति
ययेतेन हविषा यजते यवुषेण देवं वेद स्वोत्र जुहोति वरुणाय स्वाहा शतभिषजे स्वाहा भेषजेभ्यः स्वाहेति अजो वादेकपादकामयत तेजस्वी ब्रह्मवर्चसे स्यामिति स एदमजायैकपदे प्रोष्ठपदेभ्यश्चरण्यरपपदे ततो वै स तेजस्वी ब्रह्मवर्चस्य भवते तेजस्वी हवै ब्रह्मवर्चसे भवति ययेतेन हविषा यजते यवुषेण देवं वेद स्वोत्र जुहोति अजायैकपदे स्वाहा प्रोष्ठपदेभ्यः स्वाहा तेजसे स्वाहा ब्रह्मवर्चसाय स्वाहेति अहिर्वै बुद्ध्यो कामयता इमां प्रतिष्ठां विन्देयेति स एदमहये बुद्ध्याय प्रोष्ठपदेभ्यः पुरोडाशम् भूमिकपालन्निरपपदे ततो वै स इमां प्रतिष्ठामविन्दत इमागौ हवै प्रतिष्ठां विन्दते ययेतेन हविषा यजते यवुषेण देवं वेद स्वोत्र जुहोति अहये बुद्ध्याय स्वाहा प्रोष्ठपदेभ्यः स्वाहा प्रतिष्ठायै स्वाहेति पूषा वा अकामयत पशुमान् स्यामिति स एदम् पूष्णे रेवत्यै चरुण्यरपपते ततो वै स पशुमान् भवते पशुमान् हवै भवति ययेतेन हविषा यजते यवुषेण देवं वेद स्वोत्र जुहोति पूष्णे स्वाहा रेवत्यै स्वाहा पशुभ्यः स्वाहेति अश्विनौ वा अकामयेताम् श्रोत्रस्विनावपधिरौ स्यावेति तावेतमश्विभ्यामश्वयुभ्याम् पुरोडाशन्विकपालन्निरवपताम् ततो वै तौ श्रोत्रस्विनावपधिरावभवताम् श्रोत्रस्विह वा अवधिरो भवति ययेतेन हविषा यजते यवुषेण देवं वेद स्वोत्र जुहोति अश्वेभ्यः स्वाहा श्वयुभ्यः स्वाहा श्रोत्राय स्वाहा श्रुत्यै स्वाहेति यमो वा अकामयत पितॄणागं राज्यमभिजयेयमिति स एतै यमायापभरणेभ्यश्चरण्यरपपते ततो वै स पितॄणागं राज्यमभ्यजयते समानानागं हवे राज्यमभिजयते ययेतेन हविषा यजते यवुषेण देवं वेद स्वोत्र जुहोति यमाय स्वाहा पभरणेभ्यः स्वाहा राज्याय स्वाहाभिजित्यै स्वाहेति अथैतदमावास्याया आज्यन्नर्वपदे कामो वा अमावास्या काम आज्यम् कामेनैव कामगं समर्थयते क्षिप्रमेण गंस काम उपनमते येन कामेन यजते स्वोत्र जुहोति अमावास्यायै स्वाहा कामाय स्वाहा गत्यै स्वाहेति चन्द्रमा वा अकामयत अहोरात्रानर्धमासान् मासानृतोन् संवत्सरमाप्त्वा चन्द्रमसः सायुज्यगं स लोकतामाप्नुयामिति स एतम् चन्द्रमसे प्रतिदृश्याये पुरोडाशम् 15 कपालन्निरपपते
ततो वै सोऽहोरात्रानर्धमासान् मासान् ऋतून् संवत्सरमाप्त्वा चन्द्रमसः सायुज्यगं स लोकतामाप्नोत् अहोरात्रान् हवा अर्धमासान् मासान् ऋतून् संवत्सरमाप्त्वा चन्द्रमसः सायुज्यगं स लोकतामाप्नोति ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति चन्द्रमसे स्वाहा प्रतिदृश्यायै स्वाहा अहोरात्रेभ्यः स्वाहा अर्धमासेभ्यः स्वाहा मासेभ्यः स्वाहा ऋतुभ्यः स्वाहा संवत्सराय स्वाहेति अहोरात्रे वा कामयेताम् अत्यहोरात्रे मुच्येमहि ननावहोरात्रे आप्नुयादामिति ते एतमहोरात्राभ्याम् चरण्यरवपता द्वयानाम् व्रीहीणाम् शुक्लानाम् च कृष्णानाम् च सवात्योर्दुग्धे श्वेतायै च कृष्णायै च ततो वै ते अद्यहोरात्रे अमुच्येते नैने अहोरात्रे आप्नुताम् अधिहवा अहोरात्रे मुच्यते नैनमहोरात्रे आप्नुतः ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति अह्ने स्वाहा रात्रियै स्वाहा अधिमुख्यै स्वाहेति उषा वा अकामयत प्रियादित्यस्य सुभगा स्यामिति सैतमुषसे चरण्यरभवते ततो वै सा प्रियादित्यस्य सुभगा भवते प्रियो ह वै समानानागो सुभगो भवति ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति उषसे स्वाहा व्युष्ट्यै स्वाहा व्यूषष्ट्यै स्वाहा व्युच्छन्त्यै स्वाहा व्युष्टायै स्वाहेति अथैतस्मै नक्षत्राय चरण्यर्वपदे यथा त्वम् देवानामसि एवमहम् मनुष्याणाम् भूयासमिति यथा हवा एतद्देवानाम् एवं हवा एष मनुष्याणाम् भवति ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति नक्षत्राय स्वाहोदेष्यते स्वाहा उद्यते स्वाहोदिताय स्वाहा हरसे स्वाहा भरसे स्वाहा भ्राजसे स्वाहा तेजसे स्वाहा तपसे स्वाहा ब्रह्मवर्गसाय स्वाहेति सूर्यो वा अकामयत नक्षत्राणाम् प्रतिष्ठा स्यामिति स एतकम् सूर्याय नक्षत्रेभ्यश्चरण्यरभवते ततो वै स नक्षत्राणाम् प्रतिष्ठा भवते प्रतिष्ठा ह वै समानानाम् भवते ययेतेन हविषा यजते यवुचैन देवं वेद सोऽत्र जुहोति सूर्याय स्वाहा नक्षत्रेभ्यः स्वाहा प्रतिष्ठायै स्वाहेति अथैतमदित्ये चरण्यर्वपदे इयं वा अदितिः अस्यामेव प्रतिष्ठते सोऽत्र जुहोति अदित्ये स्वाहा प्रतिष्ठायै स्वाहेति
अथैदं विष्णवे चरन्निर्वपदे यज्ञो वे विष्णुः यज्ञ एवान्ततः प्रतिष्ठते सोऽत्र जुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति तृतीयस्यामितो दिवि सोम आसीत् तं गायत्र्याहरत् तस्य पर्णमच्छिद्यत तत्पर्णो भवत् तत्पर्णस्य पर्णत्वं ब्रह्म वै पर्णः यत्पर्णशाखया वत्सानपाकरोति ब्रह्मणैवैनानपाकरोति गायत्रो वै पर्णः गायत्राः पशवः तस्मात् त्रीणि पर्णस्य पलाशानि त्रिपदा गायत्री यत्पर्णशाखया गाः प्रार्पयते स एवैना देवतया प्रार्पयते यं कामयेता पशुः स्यादिति अपर्णान्तस्मै शुष्काग्रामाहरेत् अपशुरेव भवते यं कामयेत पशुमान् स्यामिति बहुपर्णान्तस्मै बहुशाखामाहरेत् पशुमन्तमेवैनं करोति यत्प्राचीमाहरेत् देवलोकमभिजयेत् यदुदीचीं मनुष्यलोकम् प्राचीमुदीचीमाहरति उभयोर्लोकयोरभिजित्ये इषेत्वोर्जेत्वेत्याह इषमेवोर्जं यजमाने दधाति वायवस्थेत्याह वायुर्वा अन्तरिक्षस्याध्यक्षाः अन्तरिक्षदेवत्याः खलु वै पशवः वायव एवैनान् परिददाति प्रवायेनानेतदा करोति यदाह वायवस्थेत्युपायवस्थेत्याह यजमानायैव पशूनुपक्वयते देवो वः सविता प्रार्पयत्वित्याह प्रसोत्ये श्रेष्ठतमाय कर्मण इत्याह यज्ञो हि श्रेष्ठतमं कर्म तस्मादेवमाह आप्यायध्वमग्निया देवभागमित्याह वत्सेभ्यश्च वाजेताः पुरा मनुष्येभ्यश्चाप्यायन्त देवेभ्य एवैना इन्द्रायाप्याययते ऊर्जस्वतेः पयस्वतेरित्याह ऊर्जगं हि पयः सम्भरन्ते प्रजावतेरणमेवायक्ष्मा इत्याह प्रजात्यै मावस्तेन येषदमाघजगं स इत्याह गुप्त्यै रुद्रस्य हेदिः परिवोवृणत्वित्याह रुद्रादेवैनाश्रायते ध्रुवा अस्मिन् गोपदो स्यादभक्वेरित्याह ध्रुवा एवास्मिन् भक्वेः करोति यजमानस्य पशून् पाहेत्याह पशूनां गोपीठाय तस्मात् सायं पशवौ उपसमावर्तन्ते अनधः साधयते गर्भानां धृत्या अप्रपादाय तस्मात् गर्भाः प्रजानामप्रपादुकाः उपरेव निदधाते उपरेव हि सुवर्गो लोकः सुवर्गस्य लोकस्य समष्ट्यै देवस्य द्वादशविदुः प्रसवयित्यश्वपरशुमादत्ते प्रसोत्ये अश्विनोर्बाहुभ्यामित्याह अश्विनो हि देवानामध्वर्यो आस्ता पूष्णो हस्ताभ्यामित्याह यत्यै
यो वा ओषधेः पर्वसो वेद नैनाः स हिनस्ते प्रजापतिर्वा ओषधेः पर्वसो वेद स येनान हिनस्ति अश्वपर्श्वा बर्हिरच्छैदे प्राजापत्यो वा अश्वस्य योनित्वाय ओषधीनामहि गुंसायै यज्ञस्य घोषदसेत्याह यजमान एव रयिम् दधाति प्रत्युष्टगम् रक्ष प्रत्युष्टा अराधय इत्याह रक्षसामपहत्यै प्रेयमगाधिषणा बर्हिरच्छेत्याह विद्या वैधिषणा विद्ययैवैन दच्छैते मरुणा कृता स्वधया विदष्टेत्याह मानवीः परशुस्वधा कृता त आवहन्ति कवयः पुरस्तादित्याह शुश्रुवागम् सौवे कवयः यज्ञः पुरस्तात् मुखद एव यज्ञमारभते अछोयते तदुक्त्वा यतः कुतश्चाहरति तत्प्राच्या एव दिशो भवति देवेभ्यो जुष्टमिह बर्हिरासद इत्याह बर्हिषः समृद्धे कर्मणो न पराधाय देवानाम् परिशोतमसेत्याह यद्वा इदम् किञ्च तद्देवानाम् परिशोतम् अथो यथावस्य प्रतिप्रोच्याहेदम् करिष्यामीति एवमेव तदद्धर्यर्देवेभ्यः प्रतिप्रोच्य बर्हिर्दादे आत्मनो हि गुंसाये यावदस्तम्भान् परिदिशेत् यत्तेषामुच्छिघ्रिष्यात् अधितद्यज्ञस्य रेजयेत् एकग्रस्तम्भम् परिदिशेत् तगुम् सर्वम् दायात् यज्ञस्यानतिरेकाय वर्षवृद्धमसेत्याह वर्षवृद्धा वा ओषधयः देवबर्हिरित्याह देवेभ्य एवैनत्करोति मा त्वान्वङ्मादिर्यगित्याह हिगुंसायै पर्वतेराध्यासमित्याहर्ध्ये आच्छेत्ता ते मारिषमित्याह नास्यात्मनो हीयते य एवम् वेद देवबर्हिः शतबलशम् विरोहेत्याह प्रजा वै बर्हिः प्रजानाम् प्रजननाय सहस्रबलशाभिभयगुम् रुहेमेत्याह आशिषमेवैतामाशास्ते पृथिव्याः सम्प्रजः पाहेत्याह प्रतिष्ठित्ये अयुङ्गायुङ्गान्मुष्टेन वृणोति विशुनत्वाय प्रजात्ये सुसम्भृतात्वा सम्भरामीत्याह ब्रह्मणैवैनत्सम्भरते अदित्यैरास्नासेत्याह इयम् वा अदितिः अस्या एवैनद्रास्नाम् करोति इन्द्राण्ये सन्नहनमित्याह इन्द्राणी वा अग्रे देवतानागुम् समनह्यत सार्धोत् रध्ये सन्नह्यते प्रजा वै बर्हिः प्रजानामपरावापाय तस्मात् स्नावसन्तताः प्रजा जायन्ते पूषादेः ग्रन्थिम् ग्रत्स्नात्वित्याह पुष्टिमेव यजमाने दधाति स देवास्थादित्याह हिगुंसायै पश्चात्प्राञ्चमुपगोहति पश्चाद्वै प्राचीनगुम् रेतोऽधीयते पश्चादेवास्मै प्राचीनगुम् रेतो दधाति इन्द्रस्य त्वा बाहुभ्यामुद्यच्छ इत्याह इन्द्रियमेव यजमाने दधाति बृहस्पतेर्मूर्ध्नाहरामीत्याह ब्रह्म वै देवानाम् बृहस्पतिः
ब्रह्मणैवैनद्धरते उर्वन्तरिक्षमन्विहेत्याह गत्यै देवङ्गममसेत्याह देवानेवैनद्गमयते अनधः साधयते गर्भानाम् धृत्या अप्रपादाय तस्माद्गर्भाः प्रजानामप्रपादुकाः उपरि वणिदधाते उपरि वहि सुवर्गो लोकः सुवर्गस्य लोकस्य समष्ट्ये पूर्वेद्युरिध्मा बलिः करोति यज्ञमेवारभ्य गृहीत्वोपवसते प्रजापतिर्यज्ञमसृजत तस्योखे भस्रगुंसेताम् यज्ञो वै प्रजापतिः यत्सान्नायोखे भवतः द्वेचस्यैव तदुखे उपदधात्यप्रस्रगुंसाय शुन्धध्वम् देव्याय कर्मणे देवयज्ञाय इत्याह देवयज्ञाय एवैनानि शुन्धते मातरिश्वनो घर्मोऽसीत्याह अन्तरिक्षम् वै मातरिश्वनो घर्मः येषाम् लोकानाम् विधृत्ये द्यौरसि पृथिव्यसेत्याह दिवश्चक्येषा पृथिव्याश्च संहृता यदुखा तस्मादेवमाह विश्वधायासि परमेण धाम्नेत्याह वृष्टिर्वै विश्वधायाः वृष्टिमेवावरुन्धे दृगंहस्वमाक्वारित्याह धृत्ये असोनाम् पवित्रमसेत्याह प्राणा वै वसवः तेषाम् वा एतद्भागधेयम् यत्पवित्रम् तेभ्य एवैनत्करोति शतधारकम् सहस्रधारमित्याह प्राणेष्वेवायुर्दधाति सर्वत्वाय त्रिवृत्पलाशशाखायाम् गर्भमयम् भवति त्रिवृद्ध्वे प्राणः त्रिवृतमेव प्राणम् मध्यतो यजमाने दधाति सौम्यः पर्णः स योनित्वाय साक्षात् पवित्रम् दर्भाः प्राक् सायमधिनिदधाति तत्प्राणापानयो रूपम् तिर्यक् प्रातः तद्दर्शस्य रूपम् दार्श्यगृह्येतदः अन्नम् वै चन्द्रमाः अन्नम् प्राणाः उभयमेवोपैत्यजामित्वाय तस्मादयगम् सर्वतः पवते हुतस्तोको हुतो द्रप्स इत्याह प्रतिष्ठित्ये हविषो स्कन्धाय न हि हुतग्रः स्वाहा कृतग्रः स्कन्दते दिवि नागो नामाग्निः तस्य विप्रुषो भागधेयम् अग्नये बृहते नागायेत्याह नागमेवाग्निम् भागधेयेन समर्थयते स्वाहा द्यावा पृथिवेभ्यामित्याह द्यावा पृथिव्योरेवैनत्प्रतिष्ठापयते पवित्रवत्यानयते अपाञ्चैवौषधीनाम् जलसगुंसगुम् सृजते अथो वोषधेष्वेव पशून् प्रतिष्ठापयते अन्वारभ्यवाचै यच्छते यज्ञस्य धृत्ये धारयन्नास्ते धारयन्तैव हि दुहन्ति कामधुक्ष इत्याह तृतीयस्ये त्रय इमे लोकाः इमानेव लोकानि यजमानो दुहे अमोमिति नाम गृह्णाति भद्रमेवासाम् कर्माविष्करोति सा विश्वायुः सा विश्वव्यथा सा विश्वकर्मेत्याह इयम् वै विश्वायुः अन्तरिक्षम् विश्वव्यचाः असौ विश्वकर्मा इमानेवैताभिर्लोकानि यथा पूर्वम् दुहे
अथो यथा प्रदात्रे पुण्यमाशास्ते एवमेवैना एतदुपस्तौते तस्मात् प्रादादित्युन्नीयवन्दमाना उपस्तुवन्दः पशून् दुहन्ते बहुदुग्धेन्द्राय देवेभ्यो हविरिति वाचं विसृजते यथा देवतमेव प्रसौते देव्यस्य च मानुषस्य च व्यावृत्ये त्रिराः त्रिषत्या हि देवाः अवादयमोऽनन्वारभ्योत्तराः अपरिमितमेवावरुन्धे न दारुपात्रेण दुह्यात् अग्निवद्वै दारुपात्रम् यद्दारुपात्रेण दुह्यात् यादयाम्नाः विषाय जेत अथो खल्वाहुः पुरोडाशमुखानि वै हवेगुंषे नेदयतः पुरोडाशगं हविषो यामोऽस्तीति काममेव दारुपात्रेण दुह्यात् शूद्र एव न दुह्यात् असतो वा एष सम्भूतः यच्छूद्रः अहविरेव ददित्याहुः यच्छूद्रो दोग्धीति अग्निहोत्रमेव न दुह्याच्छूद्रः तद्धिनोत्पुनन्ति यदा खलु वै पवित्रमत्येते अथ तद्धविरिति संरच्यध्वमृतावरीरित्याह अपाञ्चैवौषधीनाम् च रसगं सृजते तस्मादपाञ्चौषधीनाम् च रसमुपजीवामः मन्द्राधनस्य साधय इत्याह पुष्टिमेव यजमाने दधाति सोमेन त्वादनक्ष्मीन्द्राय दधीत्याह सोममेवैनत्करोति यो वै सोमम् भक्षयित्वा संवत्सरगुम् सोमन्न पिबति पुनर्भक्ष्योऽस्य सोमपीतो भवति सोमः खलु वै सान्नाय्यम् य एवम् विद्वान् सान्नाय्यम् पिबति अपुनर्भक्ष्योऽस्य सोमपीतो भवति न मृण्मयेनापि दध्यात् यन्मृण्मयेनापि दध्यात् पितृदेवत्यग्रः स्यात् अयस्पात्रेण वा दारुपात्रेण वापि दधाति तद्धि स देवाम् उदन्वद्भवति आपो वै रक्षोऽग्नेः रक्षसामपहत्ये अजस्तमसि विष्णवे त्वेत्याह यज्ञो वै विष्णुः यज्ञायै वै न ददस्तम् करोति विष्णो हव्यगम् रक्षस्वेत्याह गुप्त्यै अनथः साधयति गर्भाणाम् धृत्या अप्रपादाय तस्मात् गर्भाः प्रजानामप्रपादुकाः उपरि वनिदधाति उपरि हि सुवर्गो लोकः सुवर्गस्य लोकस्य समष्ट्यै कर्मणेवान् देवेभ्यः शकेजमित्याह शक्त्यै यज्ञस्य वै सन्ततिमनः प्रजाः पशवो यजमानस्य सन्तायन्ते यज्ञस्य विच्छिद्यमनः प्रजाः पशवो यजमानस्य विच्छिद्यन्ते यज्ञस्य सन्ततिरसि यज्ञस्य त्वा सन्तत्यै शृणामि सन्तत्यै त्वा यज्ञस्येत्याहवणीयात् सन्तनोति यजमानस्य प्रजायै पशूनागम् सन्तत्यै अपः प्रणयते श्रद्धा वा आपः श्रद्धामेवारभ्य प्रणीय प्रचरते अपः प्रणयते यज्ञो वा आपः यज्ञमेवारभ्य प्रणीय प्रचरते अपः प्रणयते वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहृत्य प्रणीय प्रचरते अपः प्रणयते आपो वै रक्षोऽग्नेः रक्षसामपहत्ये अपः प्रणयते
आपो वै देवानां प्रियं धाम देवानामेव प्रियं धाम प्रणीय प्रचरते अपप्रणयते आपो वै सर्वा देवताः देवता देवालभ्य प्रणीय प्रचरते वेषायत्वेत्याह वेषायज्ञेन दादत्ते प्रत्युष्टगं रक्ष प्रत्युष्टा आराधयनित्याह रक्षसामपहत्यै धूरसेत्याह एष वैधुर्योऽग्निः तय्यदनुपस्पृश्याधीयात् अध्वर्यं च यजमानं च प्रदहेत् उपस्पृश्याद्येति अध्वर्योश्च यजमानस्य च प्रदाहाय धोर्वदय्योऽस्मान् धोर्वदितं धोर्वयं वयं धोर्वामयित्याह गौवावपुरुषो यञ्चैव धोर्वदे यश्चैनं धोर्वदे तावुभोषु चार्पयते त्वं देवानामसि सस्कृतमं पप्रितमं जुष्टतमं बह्नितमं देवहूतममित्याह यथा यजुरेवैदते अकृतमदिहविर्धानमित्याह नाद्यै नृगंहस्वमाक्वानित्याह धृत्यै मित्रस्य द्वाचक्षुषा प्रेक्षयित्याह मित्रत्वाय माभेर्मादं विच्छामात्वा हिगंसिषमित्याह हिगंसाये यद्वै किञ्च वादो नाभिवादि तत्सर्वं वरुणदेवत्यम् उर्वागायेत्याह अवारुणमेवैणत्करोति देवस्य त्वासविदुः प्रसवयित्याह प्रसोत्ये अश्विनोर्बाहुभ्यामित्याह अश्विनौ हि देवानामध्वर्यो आस्ताम् पूष्णो हस्ताभ्यामित्याह यज्ञे अग्नये जुष्टन्निर्वपामीत्याह अग्नय एवैनाञ्जुष्टन्निर्वपते त्रिर्यजुषा त्रय इमे लोकाः येषान् लोकानामाप्त्यैः तूष्णीं चतुर्थम् अपरिमितमेवावरुन्धे स एवमेवानुपूर्वकं हवेगं शनिर्वपते इदं देवानामिदमुनः सहेत्याहव्यावृत्यै स्वात्यै त्वानारात्यायित्याह गुप्त्यै तमसि भवायेषोऽन्तश्चरति यः परेण हि सुवरभिविक्षेढं वैश्वानरं ज्योतिरित्याह सुवरेवाभिविपश्यति वैश्वानरं ज्योतिः द्यावा पृथिवी हविषि गृहीत उदवेपेता दृगं हन्तान् दुर्याद्यावा पृथिव्योरित्याह गृहाणां द्यावा पृथिव्योर्धृत्यै उर्वन्तरिक्षमन्विहेत्याह गत्यै अदित्यास्तोभस्ते साधयामीत्याह इयं वा अदितिः अस्या एवैनधुपस्थे साधयति अग्ने हव्यगं रक्षस्वेत्याह गुप्त्यै हरिः ॐ श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ॐ